श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं कामेश्वरग्रहेश्वर्यै नमः। श्रीमद्देवी भागवत महापुराण மூலபாராயணம் ஸ்கந்தம் 2 அத்தியாயம் 3 கங்கை சாபம் பெற்றது. ओं नमः चण्डिकायै ऋषयो ऊचुः उत्पत्तिस्तु त्वया प्रोक्ता व्याससामिततेजसः सत्यवत्यास्तथा सूतविस्तरेण त्वया नग तथाप्येकस्तु सन्देहः चित्तेऽस्माकं तु संस्थितः न निवर्तति धर्मज्ञ कथितेन त्वया नग माता व्यासस्य या प्रोक्ता नाम्ना सत्यवती शुभा सा गतं नृपतिं प्राप्ता शन्तनुं धर्मवित्तमं निषादपुत्रीं सकतां वृतवान् नृपति स्वयं धर्मिष्ठपौरवो राजा कुलहीनाम संवृतां शन्तनो प्रथमा पत्नी काह्य त्वया प्रोक्तं पुरा सुत राजा चित्रांगदकृतः सत्यवत्या सुतो वीरो भीष्मेण मिततेजसा चित्रांगदे हते वीरे कृतस्तदनुजस्तथा विचित्रवीर्या नामासौ सत्यवत्या सुतो नृपः ज्येष्ठे भीष्मे स्थिते पूर्वं धर्मिष्ठे रूपवत्यपि कृतवान् स कथं राज्यं स्थापितस्तेन जानता मृते विचित्रवीर्ये तु सत्यवत्यति दुःखिता वधूभ्यां गोलकौ पुत्रौ जनयामास सा कथं राज्यं न भीष्माय ददौ सा वरवर्णिनी न कृतस्तु कथं तेन वीरेण दारसङ्ग्रहः अधर्मस्तु कृतः कस्मात् व्यासेनामिततेजसा ज्येष्ठेन भ्रातृ जुगुप्सितमिदं कर्म स कथं कृतवान् मुनिः शिष्टाचार कथं सूत वेदानुमितिकारकः व्यासशिष्योऽसि मेधाविन् सन्देहं चेत्तुमर्हसि श्रोतुकामा वयं सर्वे धर्मक्षेत्रे कृतक्षणाः सूत उवाच इक्ष्वाकुवंशप्रभवो महाभिषयिति स्मृतः सत्यवान् धर्मशीलश्च चक्रवर्ती नृपोत्तमः अश्वमेधसहस्रेण वाजपेयशतेन च तोषयामास देवेन्द्रं स्वर्गं प्राप महामतिः एकदा ब्रह्मसदनं गतो राजा महाभिषः सुरा सर्वे समाजग्मुः सेवनार्थं प्रजापतिं गंगा महानदी तत्र संस्थिता सेवितुं विभुम् अधोमुखासुरा सर्वे न विलोक्यैव तां स्थिताः राजा महाभिषस्तां तु निःशङ्कः समपश्यत स्थापितं प्रेमसंयुक्तं नृपं ज्ञातवती नदी दृष्ट्वा तौ प्रेमसंयुक्तौ निर्लज्जौ काममोहितौ ब्रह्माशुकोपतौ तूर्णं शशापचर्षान्वितः मर्त्यलोकेषु भूपाल जन्म प्राप्य पुनर्दिवं पुण्येन महताविष्टः त्वमाप्यसि सर्वथा गंगां ततोक्तवान् ब्रह्मा वीक्ष्य प्रेमवतीं नृपे विमनस्कौ तौ तूर्णं निःसृतौ ब्रह्मणोऽधिकात् स नृपां द्यौर्नामा तस्य भार्यात् नन्दिनीं घां ददर्शः दृष्ट्वा पतिं सा पप्रच्छ कस्येयं धेनुरुत्तमा द्यौस्तामाह वसिष्ठस्य गौरियं शृणु सुन्दरी दुःखमस्यापि पेद्यस्तु नारी वा पुरुषोऽथ वा आयुधायुर्भवेन्नूनं सदैव कथयौवनः तच्छ्रुत्वा सुन्दरी प्राह मृत्युलोकेऽस्ति मे सखी उषे नरस्य राजर्षेः पुत्री परमशोभना तस्या हेतो महाभाग सवत्सां काम्पयस्विनीम् आनय स्वाश्रमं श्रेष्ठं नन्दिनीं कामदां शुभां यावतस्या भयपीत्वा सखी मम सदैव हि
आजगामाश्रमपदं फलान्यादाय सत्वरः नापश्यत यदा धेनुं सवत्सां स्वाश्रमे मुनिः मृगयामास तेजस्वी गाह्वरेषु वनेषु अपि नासादिता यथा धेनुः शुकोपातिशयं मुनिः वारुणिश्चापि विज्ञाय दानेन वसुभिर्हृतां वसुभिर्मे हृता धेनुः यस्मान्मामवमन्यवै तस्मात् सर्वे जनिष्यन्ति मानुषेषु न संशयः एवं शशाप धर्मात्मा वसुंस्तान् वारुणि स्वयं श्रुत्वा विमनसः सर्वे प्रययोर्दुःखिताश्च ते शब्दास्म इति जानन्तं ऋषिं तमुपचक्रमुः प्रसादयन्तस्तं ऋषिं वसवः शरणं गताः तस्माद्यौर्मानुषे देहे दीर्घकालं वसिष्यति ते सप्तपति गच्छन्तीं गंगां दृष्ट्वा सरिद्वराम् ऊचुस्तां प्रणतः सर्वे शब्दां चिन्तातुरां नदीं भविष्यामो वयं देवी कथं देवाश्रुता जनाः मानुषाणां च जठरे चिन्तेयं महती हिनः तस्मात् त्वं मानुषी भूत्वा जनयास्मान् सरिध्वरे शन्तनुर्नामराजर्षिः तस्य भार्या भवानगे जाताञ्जले चास्मान् निक्षिप्स्वसुराभगे एवं शापविनिर्मोक्षो भविता नात्र संशयः तदेत्युक्ताश्च ते सर्वे जग्मुर्लोकं स्वकं पुनः गङ्गाभिर्निर्गता देवी चिन्त्य तदा च सलिला तस्मान् निःसृता वरवर्णिनी दक्षिणं शालसङ्काशं मूरुं बेजेशबानना अङ्गे स्थितां श्रियं चागमापृष्ट्वा किं वरानने ममोरवास्थितासि त्वं किमर्थं दक्षिणे शुभे सा तमाह वरारोहायदर्थं राजसत्तम स्थितां स्यङ्गे कुरु श्रेष्ठ कामयानां भजस्व मां तामवोचदो राजा रूपयौवनशालिनीं नाहं परस्त्रियं कामात् गच्छेयं वरवर्णिनीं स्थिता दक्षिणमूरुं मे त्वामाश्लिष्य च भामिनी अपत्यानां स्नुषाणां च स्थानं विद्धि शुचिस्मिते स्नुषा मे भव कल्याणे जाते पुत्रे दिवाञ्चिते भविष्यति च मे ततः कालेन कियता जाते पुत्रे वयस्विनी वनं जिगमिषु राजा पुत्रं वृत्तान्तमूचिवान् वृत्तान्तं कथयित्वा तु पुनरुचे निजं सुतं यदि प्रयाति सा बाला त्वां वने चारुहासिनी कामयाना वरारोहा तां भजेता मनोरमां न पृष्टव्या त्वया काशी मन्नियोगान्नराधिप धर्मपत्नीं च तां कृत्वा भविता त्वं सुखी किल सूत उवाच एवं सन्दिश्य तं पुत्रं भूपति प्रतिमानसः दत्त्वा राज्यश्रियं सर्वं वनं राजा विवेकः तत्रापि च तपस्तप्त्वा समाराध्य पराम्बिकाम् जगाम स्वर्गं राजासौ तेहं त्यक्त्वा स्वतेजसा राज्यं प्राप महातेजाः शन्तनुः सार्वभौमिकं प्रजां वै पालयामास धर्मदण्डो महीपतिः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसाहस्र्यां संहितायां द्वितीयस्कन्धे प्रतीपसाकाशात् शन्तनुजन्मवर्णनं नाम तृतीयोऽध्यायः। ॐ श्रीजगदम्बार्पणमस्तु।